परम पूज्य स्वामी पादानां चरणयोः वंदनं कृत्वा केवलं वाक्यद्वयं वक्तुम् इच्छामि। अहं तो आयुर्वेदज्ञः नास्मि। सामान्यः भूत्वा अहं मम बाल्यकालतः अस्माकं गृहे प्रायः सर्वेषां गृहेषु अपि गृहे आयुर्वेदस्य अनुसरणं गृहवैद्यरूपेण सर्वत्र संपूर्णे भारते अस्ति। अस्माकं गृहे अपि तद् दृष्टवान्। प्रातः किं पातव्यं किं न पातव्यं, किं खादनीयं किं न खादनीयं, सामान्यतया सर्वगृहेषु एतादृशनियमाः सन्ति। एते नियमाः आयुर्वेदनियमाः। भोजनसमये केन सह किं योजनीयं किं न योजनीयम्। इदानीं व्यञ्जनं कुर्वन्ति, व्यञ्जने केन शाकेन सह किं शाकं न योजनीयम् इति अपि नियमाः सन्ति। एतत् सर्वम् आयुर्वेदस्य एव अस्ति। न एतद् न मेलनीयं, तद् मेलयित्वा खादामः, निश्चयेन भवतः अस्वास्थ्यम् अनारोग्यं भविष्यति एव। अद्यत्वे उदाहरणार्थं पूर्वं सूर्यास्तानन्तरं भोजनं निषिद्धम् इति आसीत्। इदानीं रात्रौ मध्यरात्रौ सः पानीपूरीं खादति। एतेन इदानीं सर्वान् वयं पश्यामः। लघुबालाः अपि उदरं सर्वेषां कृशकायः इति एकः अपि न दृश्यते। अस्वास्थ्यस्य लक्षणं प्रातः शीघ्रम् उत्थानम्। इदानीम् अस्माकं आयुर्वेदवैद्याः अपि शीघ्रम् उत्तिष्ठन्ति वा? जनाः स्वामिनः वदन्तः सन्ति, जनाः निशाचराः इति। एषा स्थितिः अस्ति। एतादृशस्थितौ आयुर्वेदे उक्त स्वास्थ्यं स्वस्मिन् स्थितः इति स्वस्थः। स्वस्मिन् स्थितः। मम आरोग्यम् अन्येषाम् उपरि अवलम्बितं न। मम शरीरं, मम मनः, मम बुद्धिः कायेन वाचा मनसा इन्द्रियैः बुद्ध्या आत्मना प्रकृतेः स्वभावः। एतत् सर्वं सम्यक् भवति चेत् अहं स्वस्मिन् स्थितः, स्वस्थः। My mind is willing, but my flesh is weak. My mind is willing. मम मनः वदति एतत् करणीयं, किन्तु मम शरीरं न शृणोति। मनसा सह शरीरस्य अपि स्वास्थ्यं। तदर्थं दिनचर्या, ऋतुचर्या। शैत्यकाले किं खादनीयम्, उष्णकाले तद् न खादनीयम्। उत्तरभारते दही कदापि रात्रौ न खादन्ति। आयुर्वेदे अपि वदन्ति दधि रात्रौ न खादनीयम्। न वा? अत्रापि किन्तु रात्रौ इदानीं लस्सी पिबन्ति। उदाहरणार्थं लघु लघु नियमाः अहं चिन्तयामि। ऋतुचर्या, दिनचर्या, एतेषाम् आचरणं वास्तविकम् आयुर्वेदः इदानीं विश्वे जनप्रियः जायमानः अस्ति। गत
पञ्चवर्षपूर्वं विश्व आयुर्वेद सम्मेलनं दुबै नगरे जातम्। रशिया देशे आयुर्वेदः इदानीं जनप्रियः जायमानः अस्ति। मन्दं मन्दं MBBS MD इत्यादि अलोपति अस्ति, अलोपति स्थाने इदानीम् आयुर्वेदं सत्वबलेन अग्रे अग्रे आगच्छति। एतादृशप्रसङ्गे परमपूज्य काशीमठाधीशानाम् अनुग्रहेण एतादृशः प्रकल्पः अस्माकं पूर्वजानां ज्ञानीनां स्वामीनां तेषां तपः बलेन आयुर्वेदस्य विषये तेषां ज्ञानं ग्रन्थरूपेण यद् लिखितम् अस्ति पाण्डुलिपिग्रन्थरूपेण तस्य प्रकाशनकार्यम् अहं चिन्तयामि सम्पूर्ण आयुर्वेदजगति विशिष्टं परिवर्तनम् आनयति इति अस्माकं सर्वेषामपि विश्वासः अस्ति। अहम् इदमिदानीं दिनत्रयपूर्वम् एककार्यक्रमे आयुष मन्त्रालयस्य सचिवः राजेश कोटेचा इति अस्ति, तं मिलितवान् आसम्। तम् अहं सूचितवान् एवम् एकग्रन्थस्य रचना जायमाना अस्ति, लघुग्रन्थः किन्तु अत्यन्तं विशिष्टः ग्रन्थः, किन्तु तस्य विवरणम् अहं न जानामि। सः उक्तवान् तद् ईमेल् द्वारा ग्रन्थस्य किञ्चित् विवरणं सर्वं प्रेषयन्तु, निश्चयेन पश्यामः इति उक्तवान् अस्ति। अहं चिन्तयामि इदानीं भारतसर्वकारः अपि भारतीयम् इति यद्यदस्ति तत्सर्वम् अमृतकाले, भारतस्वातन्त्र्यस्य अमृतकाले अग्रिमपञ्चविंशतिवर्षेषु भारतस्य स्वत्वं बहिरानेतव्यम् इति भारतसर्वकारः गवर्नमेण्ट् प्रयासरतः अस्ति। अहं चिन्तयामि भारतं जगद्गुरुः आसीत्, जगद्गुरुः भविष्यति। आयुर्वेदस्य, योगस्य, भारतीयज्ञानस्य बलेन भारतं जगद्गुरुः भविष्यति। तस्यां दिशि सर्वतपस्वीनाम् अपि तपश्चर्या अस्ति। सर्वेषाम् अस्माकं प्रयासः मिलति चेत्, यथा आयुर्वेदज्ञानाम् एतादृशवटूनामपि एते द्रष्टुं लघुबालाः यदि एते गभीर अध्ययनं कुर्वन्ति, शास्त्राध्ययनं कुर्वन्ति, इदानीम् एते कोङ्कणीं जानन्ति, कन्नडं जानन्ति। अद्य अहं वार्तालापं कृतवान्, किञ्चित् किञ्चित् हिन्दीं वदन्ति, आङ्ग्लभाषां वदन्ति। अहं संस्कृतेन सम्भाषणं कृतवान्। एते वटवः संस्कृतम् इदानीं न वदन्ति, किन्तु सर्वेषां मनसि अस्ति, परमपूज्य स्वामीनां मनसि अपि अस्ति। सर्वे वटवः बालाः, बालकाश्रमस्य बालकाः एते संस्कृतेन सम्भाषणमपि कुर्युः, संस्कृतं पठन्ति, सम्भाषणमपि करणीयं, शास्त्रज्ञानम् अपि प्राप्तव्यं, गंभीर अध्ययनं करणीयम्, अनुसन्धानं रिसर्च करणीयं। योगे, आयुर्वेदे, वेदे सर्वविषयेषु एतद् कृत्वा अहं चिन्तयामि परमपूज्य स्वामीनां, वरदेन्द्रस्वामीनां, भुवनेन्द्रस्वामीनां, सुकृतीन्द्रस्वामीनां, परमपूज्य सुधीन्द्रस्वामीनां, संयमीन्द्रस्वामीनाम् अपि इच्छा या अस्ति, संकल्पः यः अस्ति, संकल्पः निश्चयेन अस्माकं सर्वेषां साधना बलेन साकारः भविष्यति इति उक्त्वा विरमामि। जयतु आयुर्वेदः, जयतु भारतम्।